त्यमं देवीं सरस्वतीं चैव ततो जयमुदीरयेत्। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः अर्जुन विषाद योगः। ओम श्री परमात्मने नमः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेताजुजुत्सवः मामका पाण्डवाश्चैव किमकुर्वत संजय। श्री संजय उवाच दृष्ट्वा तु पाण्डवानेकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। दुर्योधन उवाच पश्यैतां पाण्डुपुत्राणाम् आचार्यमहतीं च मुं व्यूढं द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महिष्वासा भीमार्जुनसमायुधि युयुधानविराटश्च द्रुपदश्च महारथः धृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरोजितकुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्यश्च विक्रान्त उत्तमौजश्च वीर्यवान् सौभद्रो द्रौपदीयश्च सर्व एव महारथाः। भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिर्जयोद्धतः अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तिदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्दच्चैः शङ्खं दद्मौ प्रतापवान्। ततः शङ्खाश्च वीर्यश्च पनबानकगोमुखाः सहसैवाभ्यहनन्त सशब्दस्तु मूलोऽभवत्। ततः सेतैर्हयैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जय पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ कस्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नविराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदीयश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्खं दद्मौ पृथक् पृथक्। सघोषो धृतराष्ट्राणां हृदयानि विदारयत् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन्। अथ व्यवस्थितान् दृष्ट्वा धृतराष्ट्रान् कुपिध्वज प्रवृत्य शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते यावदेतान् निरीक्ष्येयं जद्धो कामान् अवस्थितान् कैर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे यत्स्यमानान् अवीक्ष्येयं जयेत्यत्र समागताः। धृतराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रियचिकीर्षवः। संजय उवाच एवं मुक्तो ऋषिकेशो गूढाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थवश्चैतान् समवेतान् कुरुन्निति। तत्रापश्य स्थितान् पार्थ पितॄन्नथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सुखिंस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि।
तान् समीक्ष स कौन्तेय सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषिदन्निदमब्रवीत्। दृष्टे मानसजनान् कृष्ण जुजुत्सुन् समुपस्थितान् सिदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथोश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसते हस्तात् तक्षैव परिदह्यते न च शोक्नु मम स्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा सजनमाहवे न कांक्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा। ये समर्थे कांक्षितं नो राज्यं भोगः सुखानि च त इमे अवस्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यः पितरः पुत्रा तथैव च पितामहाः मातुला श्वशुरः पौत्रा श्याला सम्बन्धिनस्तथा एतान्यगन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किं नो मही कृते। निहत्योधास्तराष्ट्रान् नौकाप्रीतिः स्यज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैताना तथा इनः। तस्मान्नरः वयं हन्तुं धातराष्ट्रान् सबान्धवान् स्वजनं हि कथं हत्वा सुखी न सममाधवः। यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनाः धर्मे नष्टे कुलं कृष्ण मधर्मोऽभिभवेत्युत अधर्माभिभवत् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वाष्णेय जायन्ति पर्णशङ्करः। शङ्करो नरकायैव कुलघ्नानं कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रिया। दोषैरेतैः कुलघ्नानां वर्णशङ्करकारकैः उत्साद्यन्ति जातिधर्माः कुलधर्मास्तु शाश्वताः। उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवतीत्यनुशुश्रुम। अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः। यदि माम प्रतीकारमशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्यो स्तन्म्यक्षेमन्तरं भवेत्। एवं मुक्तार्जुनः शङ्खे रथोप्यस्थ उपाविशद् विसृज्यं सशरं चापं शोकसंविघ्नमानसः। जय जय श्रीमद्महाभारती शतसाहस्र्यां संहितायां वैयासिक्यां भीष्मपर्वणि श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमोऽध्यायः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ओम नमो भगवते वासुदेवाय। वन्दे गुरुपदद्वन्द्वं भक्तवृन्दसमन्वितं श्रीचैतन्यप्रभुं वन्दे नित्यानन्दसहोदितं श्रीनन्दनन्दनं वन्दे राधिकाचरणद्वयं गोपीजनसमायुक्तं वृन्दावनमनोहरम्।
आजानुलम्बितभुजौ कनकावदातौ सङ्कीर्तनैकपितरौ कमलायुधक्षौ विश्वम्भरौ द्विजबरौ जुगधर्मपालौ वन्दे जगत्प्रियकरौ करुणावतारौ आनन्दलीलामय विग्रहाय हेमावदिव्यच्छविसुन्दराय तस्मै महाप्रेमरसप्रदाय चैतन्यचन्द्राय नमो नमस्ते। पादौ जदीयौ प्रथमद्वितीयौ तृतीयतुर्यौ कथितौ चतुरु नाभिस्तथा पञ्चमयेव षष्ठभुजन्तरं दुर्जुगलं ततन् कण्ठस्तु राजन्नवमर्जदीयौ मुखारविन्दं दशमो प्रफुल्लम् एकादशो यस्य ललाटपटं शिरोपितो द्वादश एव भाति तमादिदीपं करुणानिधानं तमालवर्णं सुहितावतारम् अपार संसार समुद्र सेतुं भजामहे भागवत स्वरूपम्। ओं नमो भगवते वासुदेवाय। अस्ति शस्तरुणीकराग्रविगलत्कल्पप्रसूनाप्लुतं वस्तु प्रस्तुतवेणुनादलहरी निर्वाणनिर्व्याकुलं स्रस्तस्रस्तनिबद्धनि विविलसद् गोपीसहस्रावृतं हस्तन्यस्तनतापवर्गमखिलो दारं किशोराकृति। श्रीमद्भागवत महापुराणम्। ओं नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्यं। कृष्णं नारायणं वन्दे कृष्णं वन्दे प्रियप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे वृतासुतम्। अथ प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवो विनेदो तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनमभिवादमहामतिं कथामृतरसस्वाद कुशलः शौनकब्रवीद्। श्रीशौनक उवाच अज्ञानध्वंसविध्वंस कोटिसूर्यसमप्रभ सुताख्याहि कथासारं मम कर्णरसायनं भक्तिज्ञानविरागाप्तो विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवैः क्रियते कथम् इह घोरे कलौ प्रायो जीवश्च सुरतां गतः क्लेशक्रान्तस्य तस्यैव शोधने किं परायणं श्रेयसां यद् भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत् साधनं तद्वदाधुना चिन्तामणिर्लोकसुखं सुरद्रुःसर्गसम्पदं प्रयच्छति गुरुः प्रीतो वैकुण्ठं योगिदुर्लभं। सूत उवाच प्रीतिः शौनकचित्ते ते यतो वच्मि विचर्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्त्योगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखग्रास त्रासनिर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौकीरेण भासितम्। एतस्माद् परं किञ्चित् मनशुद्धै न विद्यते जन्मान्तरे भवेत् पुण्यां तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभयां संस्थिते सुखे सुधाकुम्भं गृहीत्वैव देवास्तत्त्वसमागमन् सुखं नत्वा वदन् सर्वे सकार्यकुशलासुराः कथासुधां प्रयच्छस्व गृहीत्वैव सुधामिमाम्। एवं विनिमये जाते सुधाराज्ञप्रपीयतां प्रपश्याम वयं सर्वे श्रीमद्भागवतामृतं। कशोधाकथालोके कक्काचोकमुनिर्महान्
ब्रह्मरात विचार्यैवं तदा देवाञ्जहासः अवंस्तांस्तांश्च विज्ञाय न ददौ स कथामृतं श्रीमद्भागवती वार्ता शूराणामपि दुर्लभा राज्ञो मोक्षं तदावीक्ष्य पुरा धाता विस्मितः सत्यलोके तुलं वध्या तोलयत्साधनन्यजः लघुन्नन्यानि जातानि गौरवेण इदं महद् तदा ऋषिगणा सर्वे विस्मयं परमं जजुः मेनीरि भगवद्रूपं शास्त्रं भागवतं खलु पठनात् श्रवणात् सद्यो वैकुण्ठफलदायकं सप्ताहेन सुतं चैतत् सर्वथा मुक्तिदायकं सनकाद्वै पुरा प्रोक्तं नारदाय दयापरैः यद्यपि ब्रह्मसम्बन्धात् श्रुतमेतत् सुदर्शिना सप्ताहश्रवणविधि कुमारस्तस्य भाषितः लोकविग्रहमुक्तस्य नारदस्य स्थिरस्य च विधिश्रवे कुतः प्रीति संयोगः कुत्रतैः सह श्रीसूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं सुखेन मम यत्प्रोक्तं रहस्यं विचार्य च एकदा हि विशालायां चत्वारो ऋषयो मलाः सत्संगार्थं समायाता तदृशुस्तत्र नारदम् श्रीकुमारा ऊचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव इदानीं शून्यचित्तोऽसि गतवित्तो यथा जनः तवेदं मुक्तसङ्गस्य नोचितं वद कारणं श्रीनारद उवाच अहं तु पृथिवीं जातो ज्ञात्वा सर्वोत्तमामिति पुष्करञ्च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममान इतस्ततः नापश्यं कुत्रचिच्छर्म मनः सन्तोषकारकम् कलिना धर्ममित्रेण धरेयं बाधिताधुना सत्यं नास्ति तपः शौचं दयादानं न विद्यते उदरं भरिणो जीवा वराकः कूटभाषिणः मन्दः सुमन्दमतयो मन्दभाग्या उपद्रुताः पाखण्डा निरतः सन्तो विरक्ताः सपरिग्रहाः तरुणी प्रभुतागीः श्यालको बुद्धिदायकः कन्या विक्रयिणो लोभात् दम्पतीनां च कल्कनम् आश्रमा जवनैरुद्धा तीर्थानि सरितस्तथा देवतायतनान्यत्र दुष्टर्नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावनले नद्य साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूलः द्विजातयः कामिन्यो केशशूलिन्यः सम्भवन्ति कलाभिः एवं पश्यन् कलिर्दोषान् पर्यटन्न बनीमहं जामुनं तटमापन्यो यत्र लीला हरिरभूत् तत्राश्चर्यं मया दृष्टं श्रियतान्तन्मुनीश्वराः एका तु तरुणी तत्र निःसन्नखिन्नमानसा विद्धौ द्रौपदितौ पार्श्वे निःश्वसन्तावचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदती च तयोः पुरः दशदिक्षु निरीक्षन्ति रक्षितारं निजं वपुः विद्यमानशतस्त्रीभिर्बध्यमानः मुहुर्मुहुः दृष्ट्वा दुराद्गतः सोऽहं कौतुकेन तदन्तिकां मां दृष्ट्वा चोत्थिता बाला बेहला च ब्रवीद्वचः बाल उवाच भो भो साधुखणं दिष्ट मच्चिन्तमपि नाशय दर्शनं तव लोकस्य सर्वथागहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतो दर्शनं तदा श्रीनारद उवाच पाशित्वं काभिमौचेमा नार्यका पद्मलोचना वद देवी सविस्तारं स्वस्य दुःखस्य कारणं श्रीबाल उवाच अहं भक्तिरिति ख्याता इमौ मे तनयो मतो ज्ञानवैराग्यनामानौ
कालजोगेन जर्जरौ गङ्गाद्यासरितश्चेमा मत्स्यवार्तं समागताः तथापि न च मे श्रेयः सेवितायाः सुरैरपि इदानीं शृणु मद्वार्तां सच्चित्तस्तं तपोधन वार्ता मे विदत्याप्यस्ति तां श्रुत्वा सुखमावह उत्पन्नाद्रविडेशाहं विद्धिं कर्णाटके गता कच्चिन् महाराष्ट्रे गुर्जरी जीर्णतां गता तत्र घोलकलिर्योगात् पाखण्डै खण्डिताङ्गकः दुर्बलाहं चिरं जाता पुत्राभ्यां सह मन्दतां वृन्दावनं पुनः प्राप्य नवीनेव स्वरूपिणी जाताहं युवती सम्यक् पृष्ठरूपा तु साम्प्रतम् इमौ तु सहितावत्र सुतो मे क्लिशतसहस्रमाद् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरदत्तं समायातौ तेन दुःखेन दुःखिता साहं तु तरुणी कस्मात् सुतौ वृद्धा विमौ कुतः त्रयाणां सहचारित्वाद् वैपरीत्यं कुतः स्थितं कटति जरठा माता तनयो तरुणौ तनयाभिति अतः शोचामि चत्मानं विस्मयाविष्टमानसा वदयोगनिधि धीमन् कारणं चात्र किं भवेत् श्री नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत्तवानघि न विषादतया कार्यो हरिः संते करिष्यति सूत उवाच क्षणमात्रेण तद्ज्ञात्वा वाक्यमुच्ये मुनीश्वराः श्रीनारद उवाच शृणस्वावहिता बाले योगोऽयं दारुणकलिः तेन लुप्तः सदाचारो योगमार्गस्तवांसि च जना अघासुरायन्ति षट्दुष्कर्मकारिणः ये सन्त विषीदन्ति प्रहृष्यन्ति ह्यसाधव दत्ते धैर्यं तु यो धीमान् सधीरः पण्डितोऽथवा अस्पृश्यान् बलोक्येयं शेषभारकरीधरा वर्षे वर्षे क्रमज्जाता मङ्गलं नापि दृश्यति न त्वामपि सुतैः साकम् कोपि पश्यति साम्प्रतम् उपेक्षितानुरागान्धैर्जर्जर तेन संस्थिता वृन्दावनस्य संयोगात् पुनस्तं तरुणी न वा धन्यं वृन्दावनं तेन भक्तिर्नित्यति यत्र च अत्रे मोग्राहका भावान् नजरामपि मुञ्चतः किञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्नतो नयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो ह्यशुचिकलेः प्रवृत्ते तु कलौ सर्प सारं कुत्र गतो महान् करुणापरेण हरि नाप्यधर्मः कथमीक्षति इमं मे संशयं छिन्दी तद्वाचा सुखितस्म्यहं श्रीनारद उवाच यदि दृष्टस्तया बाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामीति भद्रे कस्मलं ति गमिष्यति यदा मुकुन्दो भगवान् क्षां त्यक्त्वा सपदं गतः तद्दिनात् कौलिरायातः सर्वसाधनबाधकः दृष्टो दिग्विजयी राज्ञा दिनवच्छरणं गतः न मया मारुणीयोऽयं सारंग इव सारभोग यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् कलौ केशवकीर्तनाद् एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुरातः स्थापितवान् कलिजानं सुखाय च कुकर्मचरणात् सारः सर्वतो निर्गतोऽधुना पदार्था संस्थिता भूमौ बीजहीनास्तु सा यथा विप्रैर्भागवती वार्ता गेहे गेहे जने जने कारिता कणलोभेन कथा सारस्ततो गतः अत्युग्रभूरिकर्माणो नास्तिकारौरवाजनः त्योऽपि तिष्ठन्ति तीर्थेषु तपःसारस्ततो गतः
ते अपि तिष्ठन्ति तीर्थेषु तपः सारस्ततो गतः मनसश्चर्यया लोभात् दम्भात् पाखण्ड संश्रयात् शास्त्रानभ्यसनच्चैव ज्ञानयोगेन शास्त्रानभ्यसनाच्चैव ध्यानयोगफलं गतं पंडितास्तुकलत्रेण रमन्ति महिषा इव पुत्रस्योत्पादने दक्षा अदक्षा मुक्तिसाधने नो हि वैष्णवता कुत्र संप्रदाय पुरस्सराः एवं प्रलयतां प्राप्तो वस्तुसारस्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्ष सहते निकटे स्थितः श्रीसुत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुच वचो भूयः श्रूयतां तच्च शौनक भक्तिरुवाच सुरर्षि त्वं हि धन्योऽसि मद्भाग्येन समागताः साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां जस्य कायाधवस्ति वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि जातो जत्कृपातो ध्रुवयं सकलकुशलपात्रं ब्रह्मपुत्रं न तस्मि। जय जय श्री पद्मपुराणे उत्तरखंडी श्रीमद्भागवत महात्म्ये भक्तिनारद समागमो नाम प्रथमोऽध्यायः। कृष्णाय वासुदेवाय देवकीनंदनाय च नंदगोपकुमाराय गोविंदाय नमो नमः। ओं नमो भगवते वासुदेवाय। बोल भक्तवत्सल भगवान की जय। श्री राधा माधव लाल की जय। जय जय श्री राधेश्याम निताय गौर हरि बोल।